ఓం శ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే నమః వరవరద సర్వజనం మే వశమానయ స్వాహ ఓం ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః శివశక్త్యైకరూపిణ్యే ఓం నమః శివాయ ఓం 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 శ్రీ గురుభ్యో నమః ముగుల్చల్ల వేణుగోపాల దత్తాత్రేయ నమః ఓం రాం దత్తాత్రేయ నమః శ్రీమాత్రే నమః ఓం శ్రీ సుబ్రహ్మణ్యాయ నమః కుమారోపనిషత్ अंभोधि मध्ये रविकोट्यनेक प्रभां ददात्याश्रित जीव मध्ये ओम हंसः ओम तस्मै कुमाराय नमो अस्तु अंभोधि मध्ये रविकोट्यनेक प्रभां ददात्याश्रित जीव मध्ये ओम हंसः ओम तस्मै कुमाराय नमो अस्तु विराजयोगस्य फलेन साक्ष्यं ददाति नमः कुमाराय तस्मै ओम हंस ओम तस्मै कुमाराय नमो अस्तु योतीतकाले स्वमतात् गृहीत्वा कृतिं करोत्यन्यजीवान् स्वकोले ओम हंसः ओम तस्मै कुमाराय नमो अस्तु यस्यां च जीवेन सम्प्राप्नुवन्ति द्विभागजीवांश समैककाले ओम हंसः ओम तस्मै कुमाराय अस्तु रसोदायान्नादहृदि स्थितेन मन्त्राण्यजीवं प्रकटीकरोति ओम हंसः ओम तस्मै कुमाराय नमो अस्तु बान्धव्यकल्लोलहृद्वारिदूरे विमानमार्गस्य च यः करोति ओम हंसः ओम तस्मै कुमाराय नमोऽस्तु सद्दीक्षया शास्त्रशब्दस्मृतिर्हृदात्वा तां च चिन्नादनुभूतिरूपम् ओम हंसः ओम तस्मै कुमाराय नमोऽस्तु दीक्षाविधिज्ञानचतुर्विधान्य प्रचोदयान्मन्त्रदैवाद्वरस्य ओम हंसः ओम तस्मै कुमाराय नमोऽस्तु ओच्यद्भुते सप्तभिरेव मन्त्रै दत्त्वा सुखं कश्चित् यस्य पादम् ओम हंसः ओम तस्मै कुमाराय नमोऽस्तु स्वस्वाधिकारांश्च विमुक्तदेवाः शीर्षेण संयोगयेद्यस्य पादम् ओम हंसः ओम तस्मै कुमाराय नमोऽस्तु ओंकारशब्देन सृष्टिप्रभावं जीवस्य दत्तं स्ववरेण येन ओम हंसः ओम तस्मै कुमाराय नमोऽस्तु वीराजपत्रस्थकुमारभूतिं यो भक्तहस्तेन संस्वीकरोति स सर्वसम्पत्समवाप्तिपूर्णः भवेद्धि संयाति तं दीर्घमायुः एतादृशानुग्रहभासिताय साकल्यकोलाय वैषण्मुखाय ओम हंसः ओम तस्मै कुमाराय नमोऽस्तु ओम श्री सुब्रह्मण्याय नमः कुमारोपनिषत् समाप्तम् अथ कंदोपनिषत् ओम सुब्रह्मण्याय नमः ओम सुब्रह्मण्याय नमः ओम सुब्रह्मण्याय नमः स्कंदोपनिषत् यत्र संभिन्नतां जाति स्वातिरिक्तविदादकृतिः संविन्मात्रं परं ब्रह्म तत्त्वमात्रं विजृम्भते ओम सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानगणयेवास्मि शिवोऽस्मि किमतः परं न निजं निजवद्भात्यन्तःकरणदृम्भणात् अंतःकरणनाशेन
संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाह मदं ताहम् अजोऽस्मि किमतः परं व्यतिरिक्तं जडं सर्वं स्वप्नवच्छ विनश्यति चिज्जडानां तु यो द्रष्टा सोच्युतो ज्ञानविग्रहः स एव हि महादेवः स एव हि महाहरिः स एव हि ज्योतिषां ज्योतिः स एव परमेश्वरः स एव हि परं ब्रह्म तद्ब्रह्माहं न संशयः जीवः शिवः शिवो जीवः स जीवः केवलः शिवः तुषेण बद्धो व्रीहिः स्यात्तुषा भवेन तण्डुलः एवं बद्धस्तदा जीवः कर्मनाशे सदाशिवः पाशबद्धस्तदा जीवः पाशमुक्तः सदाशिवः शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णोश्च हृदयं शिवः यथा शिवमयो विष्णु एवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदास्युः शिवकेशवयोस्तथा देहो देवालयः प्रोक्तः स जीवः केवलः शिवः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत् अभेददर्शनं ज्ञानं ध्यानं निर्विषयं मनः स्नानं मनोमलत्यागः शौचमिन्द्रियनिग्रहः ब्रह्मामृतं पिबेद्वैक्ष्य माचरेद्देहरक्षणे वसेदेकान्तिको भूत्वा चैकान्ते द्वैतवर्जिते इत्येवमाचरेद्दीमांसा एवं मुक्तिमाप्नुयात् श्रीपरमधाम्ने स्वस्ति चिरायुष्योन्नम इति विरिञ्चि नारायण शङ्करात्मकं नृसिंहदेवेश तव प्रसादतः अचिन्त्यमव्यक्तमनन्तमव्ययं वेदात्मकं ब्रह्म निजं विजानते तद्विष्णो परमं पदं सदा पश्यन्ति सूरयः दिवीव चक्षुराततं तद्विप्रासो विपन्यवो जागृवांसः समिन्धते विष्णोर्परमं पदं विचित्येतन्निर्वाणानुशासनमिति वेदानुशासनमित्युपनिषत् ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 इति स्कन्दोपनिषत् समाप्तः। लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु। ओम शांति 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 स्वस्ति।